दशमस्कन्धः अथ त्रयस्त्रिंशोऽध्यायः 33rd chapter। श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचस्सुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिशः तत्रारभत गोविन्दो रासक्रीडामनुव्रतैः श्रीरत्नैरन्वितप्रीतैः अन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासा मध्ये द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नपस्तावत् विमानशतसङ्कुलं दिवौकसां सदाराणामौत्सुक्यापकृतात्मना ततो दुन्दुभयोने दुहूर्पेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सस्त्रीकास्तद्यशोमलम् फलयानां नूपुराणां किङ्किणीनां च योषिताः सप्रियाणामभूच्चप्तः तुमुलो रासमण्डले तत्रादिशुशुभेताभिः भगवान् देवकीसुतः मध्ये मणीनामैमाना महामरकतो यथा पादन्यासे भुजविदुतुभिः सस्मिते भ्रूविलासे मध्यन्मध्ये चिलकुचपटैः कुण्डलैः गण्डलोलैः स्विद्यन्मुख्य कपररशना ग्रन्थय कृष्णवद्वो गायन्त्यस्तं तडितैव तामेकचक्रे विदेचुः उच्चे जगुरुनित्यमाना रक्तकण्ठ्योर्निप्रियाः कृष्णादिवर्षमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातीरमिश्रिताः उन्निन्ये पूजिता तेन प्रियता साधु साध्विती तदेव ध्रुवमुन्निन्ये तस्यैवानं च भगवदात् काचिद्रासपरिश्राद्धा पार्श्वस्थस्य गदावृतः जग्राहबाहुना स्कन्दं श्रतत्वलयमन्दिका तत्रैकांसकदम्बाहुं कृष्णस्योत्पलसौरभम् चन्दनानिप्तमाग्राय कृष्णरोमाक्षुम्बः कस्याचिन्नाट्य विक्षिप्त कुण्डलद्विषमण्डितं गण्डं कण्ठे सन्ददत्या अतात्ताम्बूलचर्विदं नृत्यन्ती गायती काचिते कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्राद्धादात्सरयो शिवं गोप्यो लब्ध्वाच्युतं कान्तं श्रिय एकान्तवल्लभं गृहीतकण्ठ्यः दद्वोर्भ्याम् गायन्त्यस्तं विजग्निवे कर्णोत्पलालकविटङ्ग कपोलगर्मवक्त्रश्रियो मलयनूपुरघोषवाद्यैः गोप्यः समं भगवता नडुदुष्पकेशस्त्रस्त्रजो भ्रमरगायकरासगोष्ठ्या एवं परिष्मृङ्गकराभिवर्ष स्निग्धे क्षणो धाम विलासहासे प्रेमेरमेशो व्रजसुन्दरीभिः यथार्भगस्वप्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रबुधा कुलेन्द्रियाः केशानुकूलं कुचपट्टिकां वा नाजः प्रतिव्योडमलं प्रजस्त्रियो विस्तस्तमालाभरणा कुरुद्वः कृष्णविक्रीडितं वीक्ष्य मुमुहुः केचन स्त्रियः कामान्तिदाशशाङ्गस्तः सगनो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः प्रेमे स भगवान् ताभिः आत्मा रामोऽपि लीलया तासामतिविहारेण शान्तानामदनानि सह रामृजत्करुणप्रेम्णा शन्तमेनाङ्गपाणिना गोप्यस्फुरत्पुरट कुण्डल कुण्डलद्विग्गण्डश्रिया सुतिर्हासनिरीक्षणेन मानं ददत्यर्षपक्ष्य जगुकृतानि पुण्यानि तत्कररुहस्पर्शप्रमोदाः तावर्युतस्रममपोहितुमङ्गसङ्गकृष्णस्रजश्च कुचकुङ्कुमरञ्चितायाः गन्धर्वपालिविरणोद्धृत आविशद्वाः श्राद्धो गजीभिरिबराडिव भिन्नसेतुः सौम्यस्य लं युवतिभिः परिशिच्यमानः प्रेम्णेक्षितः प्रहसतीभिरितस्ततोऽङ्ग वैमानिकैः सुमवर्षिभिरीड्यमानो प्रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलः प्रसूनगन्धानिलजुष्टदिक्तटे चचारभृङ्गभ्रमदागणा विदोयतामदच्युद्विरतकरणे करेणुभिः एवं शशाङ्कांशि विराजिता निशाः स सत्यकामोऽनुगताबलागणः शिशेव आत्मन्यवर्धसौरथः सर्वाशरत्काव्यगदा रसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः सकतं धर्मसेतूना वक्ता कर्ता विरक्षिता प्रदीपं माचरद् ब्रह्मण्ड परदारा विमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितं किमभिप्रायेतं नः संशयं चिन्ति सुव्रत श्रीशुको उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसम् तेजीयसां दोषाय वन्ये सर्वभुजो यथा नैतत् समाचरे जातु मनसापि यदीश्वरः विनश्यति आचरन्नोद्यात्
अथ रुद्रोऽब्धिजं विषम् ईश्वराणावचः सत्यं तथैवाचरितं क्वचित् तेषां यत्प्रवचो युक्तं बुद्धिमान् तत्समाचरेत् शलाधरितेनैषामिह स्वार्थो न विद्यते विपर्गयेण वानन्तरा निरहङ्कारिणां प्रभो किमुदा किल सत्त्वानां दीर्घिन्मध्ये दिवौकसाम् ईशितुश्च ईशितव्यानां कुशला कुशलान्वयः यत्पादपङ्गतपरागणिषे वितृप्ता योगप्रभाविता किल कर्मबन्धाः स्वैरं चरन्ति गुणयोऽपि न नक्यमानाः नस्येच्छया तव पुष उत एव दपन्दः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेनेह देहवाक् अनुग्रहाय भूतानां मानुषं देहमासितः भजते तादृशी क्रीडाया श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानां सुभाश्वस्तान् स्वान् स्वान् दारान् रजौकसः ब्रह्मरात्रा उपावृत्ते वासुदेवानुमोदिताः मोदिताः निच्छन्त्यो ईर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधू विदितं च विष्णोः श्रद्धान्वितो अनुसूयादवन्नयेभ्यः भक्तिं परां भगवती प्रतिलभ्य कामं हृद्रोगमाश्वपयिनोऽतीयचिरेण धीरः विक्रीडितं व्रजवधू विदितं च विष्णोः श्रद्धान्वितो अनुसूयादवर्णयेभ्यः भक्तिं परां भगवती प्रतिलभ्य कामं हृद्रोगमाश्वपयिनोऽतीयचिरेण धीरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडावर्णनं नाम त्रयस्त्रिंशो अध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय। रासलीला